कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते एकादशस्कन्धे अथ तृतीयोऽध्यायः। राजोवाच परस्य विष्णोरीशस्य मायिनामपि मोहिनीं मायां वेदितुमिच्छामो भगवन्तो ब्रुवन्तु नः। नानुतृप्येजुषन् युष्मद् वचो हरिकथामृतं संसारतापनिस्तप्तो मृत्यस्तत्तापभेषजम्। अन्तरिक्ष उवाच एविर्भूतानि भूतात्मा महाभूतैर्महाभुज ससर्जोच्चावचान्याद्यः स्वमात्रात्मप्रसिद्धये। एवं सृष्टानि भूतानि प्रविष्ट पञ्चधातुभिः एकदा दशदात्मानं विभञ्जञ्जुषते गुणान्। गुणैर्गुणान् सभुञ्जान आत्मप्रद्योतितैः प्रभुः मन्यमान इदं सृष्टम् आत्मानमिह सज्जते। कर्माणि कर्मभिः कुर्वन् स्वनिमित्तानि देहवृत् तत्तत्कर्मफलं गृह्णन् भ्रमतीह सुखेतरम्। इत्थं कर्म गतिर्गच्छन् बह्वभद्रवहा पुमान् आभूतसम्प्लवात्सर्ग प्रलयावश्नुते वशः। धातुपप्लवासन्ने व्यक्तं द्रव्यगुणात्मकम् अनादिनिधनकालो यव्यक्तायापकर्षति। शतवर्षायनावृष्टिर्भविष्यत्युल्बणा भुवि तत्कालोपचितोष्णार्को लोकास्त्रीन् प्रतपिष्यति। पातालतलमारभ्य सङ्कर्षणमुखानलः दहन्मूर्धशिखो विश्ववर्धते वायुनेरितः। सांवर्तको मेघगणो वर्षति स्म शतं समा धाराभिर्हस्तिहस्ताभिर्लीयते सलिले विराट्। ततो विराजमुत्सृज्य वैराजपुरुषो नृप अव्यक्तं विशते सूक्ष्मं निरिन्धन इवानलः। वायुना हृतगन्धाभू सलिलत्वाय कल्पते सलिलं तद्धृशरसं ज्योतिषड्वायोपकल्पते। हृद्रूपं तु तमसा वायो ज्योतिप्रलीयते हृतस्पर्शोऽवकाशेन वायुर्नभशिलीयते। कालात्मना हृतगुणं नभ आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सह वैकारिकैर्नृप। प्रविशन्ति अहङ्कारं स्वगुणैरहमात्मनि एषा माया भगवतः सर्गस्थित्यन्तकारिणी। त्रिवर्णावर्णितास्माभिः किं भूय श्रोतुमिच्छसि। राजोवाच यथैतामेश्वरीं मायां दुस्तराम कृतात्मभिः तरन्त्यज स्थूलधियो महर्ष इदमुच्यताम्। प्रबुद्ध उवाच कर्मण्यारभमाणानां दुःखहत्यै सुखाय च पश्येत्पाकविपर्यासं मिथुनीचारिणां नृणां। नित्यादिर्तेन वित्तेन दुर्लभेनात्ममृत्युना ग्रहापत्याप्तपशुभिः का प्रीतिः साधितैश्चलैः। एवं लोकं परं विद्यान् नश्वरं कर्म निर्मितं सतुल्यातिशयध्वंसं यथा मण्डलवर्तिनां। तस्माद्गुरुं प्रपद्येत जिज्ञासु श्रेयोत्तमं शाब्दे परे च निष्णातं ब्रह्मण्योपशमाश्रयम्। तत्र भागवतान् धर्मान् शिक्षेत् गुरवात्मदैवतः अमाययानुवृत्त्यायै तुष्येदात्मात्मदो हरिः। सर्वतो मनसो सङ्गम् आदौ सङ्गं च साधुषु दयां मैत्रीं प्रशयं च भूतेष्वद्धा यथोचितं। शौचं तपतितिक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यमहिंसां च समत्वं द्वन्द्वसंगयोः। सर्वात्मेश्वरान्वीक्षां कैवल्यम् अनिकेततां विभक्तचिरवसनं सन्तोषं येन केनचित्। श्रद्धां भागवते शास्त्रे निन्दामन्यत्र चापिः मनोवाक्कर्मदण्डं च सत्यं समदमावपि। श्रवणं कीर्तनं ध्यानं हरेरद्भुतकर्मणः जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम्।
इष्टं दत्तं तपोजप्तं वृत्तं यच्चात्मनः प्रियं दारान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदं परिचर्यां चोभयत्र महत्सु नृषसाधुषु परस्परानुकथनं पावनं भगवद्यशः मिथो रतिर्मितस्तुष्टिर्निर्वृत्तिर्मिथमा आत्मनः स्मरन्तः स्मारयन्तस्य मिथो घोगहरं हरिं भक्त्या सञ्जातया भक्त्या दिव्युत्युत्पुलकां तनुं क्वचिद्रुदन्त्यच्युतचिन्तया क्वचित् दशन्ति नन्दन्ति वदन्त्यलौकिकाः नृत्यन्ति गायन्त्यनुशीलयन्त्यजं भवन्ति तूष्णीं परमेत्य निर्वृताः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्थया नारायणपरो मायाम् अंजस्तरति दुस्तरां राजोवाच नारायणाभिधानस्य ब्रह्मण परमात्मनः निष्ठामर्हत नो वक्तुं यूयं हि ब्रह्मवित्तमाः पिप्पलायन उवाच स्थित्युद्भवप्रलयहेतुरहेतुरस्य यस्वप्नजागरसुषुप्तिषु सर्वैश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परं नरेन्द्र नैतन्मनो विशति वागुतचक्षुरात्मा प्राणेन्द्रियाणि च यथा नलमर्च्य च स्वाहा शब्दोऽपि बोधकनिषेधतयात्ममूलम् अर्थोक्तमाह यदते न निषेधसिद्धिः सत्त्वं रजस्तम इति त्रिवदेकमादौ सूत्रं महानहमिति प्रवदन्ति जीवं ज्ञानक्रियार्थफलरूपतयोरुशक्ति ब्रह्मैव भाति सदसच्च तयो परं यत् नात्मा जनान् न मरिष्यति नेधतेषु न क्षीयते सवनवेद्यविचारिणां हि सर्वत्र शश्वदनपायुपलब्धिमात्रं प्राणो यथेन्द्रियबलेन विकल्पितं सत् अण्डेषु पेशिषु तरस्वविनिश्चितेषु प्राणो हि जीवमुपधावति तत्र तत्र सन्ने यदिन्द्रियगणेऽहमि च प्रसुप्ते कूटस्थ आशयमृते तदनुस्मृतिर्नः यर्हब्जनाभचरणे शणयोर्भक्त्या चेतोमलानि विदमेद्गुणकर्मजानि तस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षात् यथामलदृशो श्रवितिर्प्रकाशः राजोवाच कर्मयोगं वदत नः पुरुषो येन संस्कृतः विधूयेहाशु कर्माणि नैष्कर्म्यं विन्दते परम् एवं प्रश्नऋषीन् पूर्वम् अपृच्छं पितुरन्तिके नाब्रुवन् ब्रह्मणो पुत्रास् तत्र कारणमुच्यताम् आविर्होत्र उवाच कर्मा कर्म विकर्मेति वेदवादो न लौकिकः वेदस्य चैश्वरात्मत्वात् तत्र मुह्यन्ति शूरयः परोक्षवादो वेदोऽयं बालानामनुशासनं कर्ममोक्षाय कर्माणि विधत्तेयगनं यथा नाचरेयस्तु वेदोक्तं स्वयमज्ञो जितेन्द्रियः विकर्मणाय धर्मेण मृत्युर्मृत्युमुपैतिशः वेदोक्तमेव कुर्वाणो निसङ्गोऽर्पितमीश्वरे नैष्कर्म्यां लभते सिद्धिं रोचनार्था फलश्रुतिः य आशु हृदयग्रन्थिं निर्जिहीषु परात्मनः विधनोपचरेद्देवं तन्त्रोक्तेन च केशवम् लब्धानुग्रह आचार्यात् तेन सन्दर्शितागमः महापुरुषमभ्यर्चेन् मूर्त्याभिमतयात्मनः शुचि सम्मुखमासीनः प्राणसंयमनादिभिः पिण्डं विशोध्य सन्न्यास कृतरक्षोर्चयेद् हरिम् अर्चादौ हृदये चापि यथा लब्धोपचारकैः द्रव्यक्षित्यात्मलिङ्गानि निष्पाद्य प्रोक्षचासनं पाद्यादीनुपकल्प्याथ सन्निधाप्य समाहितः हृदादिविकृतन्यासो मूलमन्त्रेण चार्चयेत् शाङ्गोपाङ्गां सपाशादां तां मूर्तिं स्वमन्त्रतः पाद्यार्गाचमनीयाद्यै स्नानवाशो विभूषणैः गन्धमाल्याक्षतस्रग्भिर्
धूपदीपोपहारकैः शाङ्गं सम्पूज्य विधिवत् स्तवैः स्तुत्वा नमेद्धरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजयेद्धरेः शेषामाधाय शिरसि स्वधाम्नुद्वाशशत्कृतम् एवमन्यर्कतो यादौ अथितौ हृदये च यः जयतीश्वरमात्मानम् अचिरान्मुच्यते हि सः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे तृतीयोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्री गोविन्दाय नमो नमः।